अथ 12 सर्गः। सीताया वचनम् श्रुत्वा परुषम् राक्षसेश्वरः प्रत्युवाच ततः सीताम् विप्रियम् प्रियदर्शनाम्। यथा यथा सान्त्वयिता वश्यस्त्रीणाम् तथा तथा, यथा यथा प्रियम् वक्ता परिभूतस्तथा तथा, सन्नियच्छति मे क्रोधम् त्वयि कामः समुत्थितः। द्रवतो मार्गमासाद्य हयानिव सुसारथिः, वामः कामो मनुष्याणाम् यस्मिन् किल निबध्यते। जने तस्मिंस्त्वनुक्रोशः स्नेहश्च किल जायते। एतस्मात् कारणान्न त्वाम् घातयामि वरानने, वधार्हामवमानार्हाम् मिथ्या प्रव्रजने रताम्। परुषाणि हि वाक्यानि यानि यानि ब्रवीषि माम्, तेषु तेषु वधो युक्तस्तव मैथिलिदारुणः। एवमुक्त्वा तु वैदेहीम् रावणो राक्षसाधिपः क्रोधसंरम्भसंयुक्तः सीतामुत्तरमब्रवीत्। 2 मासौ रक्षितव्यौ मे योऽवधिस्ते मया कृतः। ततः शयनमारोह मम त्वम् वरवर्णिनि, 2भ्यामूर्ध्वम् तु मासाभ्याम् भर्तारम् मामनिच्छतीम्। मम त्वाम् प्रातराशार्थे सूदाश्छेत्स्यन्ति खण्डशः, ताम् भर्त्स्यमानाम् सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीम्। देवगन्धर्वकन्यास्ताविषे दुर्विकृते क्षणाः, ओष्ठप्रकारैरपरा नेत्रैर्वक्त्रैस्तथा पराः। सीतामाश्वासयामासुस्तर्जिताम् तेन रक्षसा, ताभिराश्वासिता सीता रावणम् राक्षसाधिपम्। उवाचात्महितम् वाक्यम् वृत्तशौटीर्यगर्वितम्, नूनम् न ते जनः कश्चिदस्मिन्निःश्रेयसि स्थितः। निवारयति यो न त्वाम् कर्मणोऽस्माद्विगर्हितात्, माम् हि धर्मात्मनः पत्नीम् शचीमिव शचीपतेः। त्वदन्यस्त्रिषु लोकेषु प्रार्थयेन्मनसापि कः, राक्षसाधमरामस्य भार्याममिततेजसः। उक्तवानस यत्पापम् क्वगतस्तस्य मोक्ष्यसे, यथा दृप्तश्च मातङ्गः शशश्च सहितौ वने, तथा द्विरदवद्रामस्त्वम् नीचशशवत् स्मृतः। सत्त्वमिक्ष्वाकुनाथम् वै क्षिपन्निह न लज्जसे, चक्षुषो विषये तस्य न यावदुपगच्छसि। इमे ते नयने क्रूरे विकृते कृष्णपिङ्गले, क्षितौ न पतिते कस्मान्मामनार्यनिरीक्षतः। तस्य धर्मात्मनः पत्नी स्नुषा दशरथस्य च, कथम् व्याहरतो माम् तेन जिह्वा पापशीर्यति। असन्देशात्तु रामस्य तपसश्चानुपालनात्, न त्वाम् कुर्म्यदशग्रीव भस्म भस्मार्हतेजसा। नापहर्तुमहम् शक्या तस्य रामस्य धीमतः, विधिस्तव वधार्थाय विहितो नात्र संशयः। शूरेण धनदभ्रात्रा बलैः समुदितेन च, अपोह्य रामम् कस्माच्चिद्दारचौर्यम् त्वया कृतम्। सीताया वचनम् श्रुत्वा रावणो राक्षसाधिपः विवृत्य नयने क्रूरे जानकीमन्ववैक्षत। नीलजीमूतसङ्काशो महाभुजशिरोधरः, सिंहसत्त्वगतिः श्रीमान् दीप्तजिह्वोऽग्रलोचनः। चलाग्रमुकुटप्रांशुश्चित्रमाल्यानुलेपनः, रक्तमाल्याम्बरधरस्तप्ताङ्गदविभूषणः। श्रोणीसूत्रेण महता मेचकेन सुसंवृतः, अमृतोत्पादने नद्धो भुजङ्गेनेव मन्दरः। ताभ्याम् सपरिपूर्णाभ्याम् भुजाभ्याम् राक्षसेश्वरः, शुशुभे चलसङ्काशशृङ्गाभ्यामिव मन्दरः। तरुणादित्यवर्णाभ्याम् कुण्डलाभ्याम् विभूषितः, रक्तपल्लवपुष्पाभ्यामशोकाभ्यामिवाचलः। सकल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान्, श्मशानचैत्यप्रतिमो भूषितोऽपि भयङ्करः। अवेक्षमाणो वैदेहीम् कोपसंरक्तलोचनः,
उवाच रावणः सीताम् भुजङ्ग इव निःश्वसन् अनयेनाभिसम्पन्नमर्थहीनमनुव्रते नाशयाम्यहमद्य त्वाम् सूर्यः सन्ध्यामिवौजसा इत्युक्त्वा मैथिलीम् राजा रावणः शत्रुरावणः सन्ददर्श ततः सर्वा राक्षसीर्घोरदर्शनाः एकाक्षीमेककर्णाम् च कर्णप्रावरणाम् तथा गोकर्णीम् हस्तिकर्णीम् च लम्बकर्णीमकर्णिकाम् हस्तिपद्यश्वपद्यौ च गोपदीम् पादचूलिकाम् एकाक्षीमेकपादीम् च पृथुपादीमपादिकाम् अतिमात्रशिरोग्रीवामतिमात्रकुचोदरीम् अतिमात्रास्य नेत्राम् च दीर्घजिह्वानखामपि अनासिकाम् सिंहमुखीम् गोमुखीम् सूकरीमुखीम् यथा मद्वशगा सीता क्षिप्रम् भवति जानकी तथा कुरुत राक्षस्यः सर्वाः क्षिप्रम् समेत्य वा प्रतिलोमानुलोमैश्च सामदानादिभेदनैः आवर्जयत वैदेहीम् दण्डस्योद्यमनेन च इति प्रतिसमादिश्य राक्षसेन्द्रः पुनः पुनः काममन्युपरीतात्मा जानकीम् प्रतिगर्जत उपगम्य ततः क्षिप्रम् राक्षसी धान्यमालिनी परिष्वज्य दशग्रीवमिदम् वचनमब्रवीत् मया क्रीड महाराज सीतया किम् तवानया विवर्णया कृपणया मानुष्या राक्षसेश्वर नूनमस्याम् महाराज न देवा भोगसत्तमान् विदधत्यमरश्रेष्ठास्तव बाहुबलार्जितान् अकामाम् कामयानस्य शरीरमुपतप्यते इच्छतीम् कामयानस्य प्रीतिर्भवति शोभना एवमुक्तस्तु राक्षस्या समुत्क्षिप्तस्ततो बली प्रहसन्मेघसङ्काशो राक्षसः सन्न्यवर्तत प्रस्थितः स दशग्रीवः कम्पयन्निव मेदिनीम् ज्वलद्भास्करसङ्काशम् प्रविवेश निवेशनम् देवगन्धर्वकन्याश्च नागकन्याश्च तास्ततः परिवार्य दशग्रीवम् प्रविशुस्ता गृहोत्तमम् समैथिलीम् धर्मपरामवस्थिताम् प्रवेपमानाम् परिभत्स्य रावणः विहाय सीताम् मदनेन मोहितः स्वमेव वेश्म प्रविवेश रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 12 सर्गः।